ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततम्। अयं पाठः याज्ञवल्क्य स्मृतौ प्रायश्चित्ताध्याये आपद्धर्म प्रकरणं भवति। अस्य प्रकरणस्य आदौ तो विज्ञानेश्वरः मिताक्षरायां लिलेख आपद्यपि च कष्टायां सद्यः शौचं विधीयते। कष्टायां सद्यः शौचं अशौचस्य प्रकरणम् आदौ आसीत्। अतः तो मिताक्षरायां लिखति कष्टायां सद्यः शौचं यदि चेत् शौच अशौचस्य या व्यवस्था वर्तते दशाः शौचः त्रयः शौचः तो अनेन प्रकारेण यदि चेत् कश्चित् तादृशः कष्टे अस्ति महाज्वरः सन्निपातः वर्तते आपत्कालः वर्तते तत्र सद्यः शौचस्य व्यवस्था कृता। सद्यः शौचादि अनुकल्म इदानीं प्रसंगात् प्रतिग्रहो अधिको विप्रे याजनाध्यापने तथा आपद्धर्म किं भवति। यदि चेत् आपत्कालः समागतः आपत्काले इत्युक्ते किम् अनावृष्टिः अतिवृष्टिः स्वास्थ्यस्य प्रातिकूल्यं कालस्य प्रातिकूल्यं महामारी तत्र किं कर्तव्यम् आपद्धर्म विषये प्रतिग्रह अधिकः विप्रे याजनाध्यापने तथा यद्यपि सामान्यः धर्मः विप्रस्य किं वर्तते तो सामान्यः धर्मः वर्तते यजनाय तो अध्यापनम् अध्ययनं दानं प्रतिग्रहं यजनाध्यापनं यजनं याजनं तथा। तो यजनं याजनं दानं प्रतिग्रहं दानं दद्यात् प्रतिग्रहणं गृह्णीयात् प्रतिग्रहः दानं गृह्णीयात् दानं च दद्यात् गृहे यज्ञं कुर्यात् यजमानस्य गृहे गत्वा यज्ञं कारयेत्। अनेन प्रकारेण षट्कर्माणि विहितानि विद्यन्ते ब्राह्मणस्य। तत्र आपद्धर्म विषये आपत्काले किं कर्तव्यं यदि चेत् ब्राह्मणस्य यः सामान्यः धर्मः प्रोक्तः वर्तते सामान्यकाले यः धर्मः निश्चितः नियतः कृतः तेन धर्मेण यदि तस्य कार्यं न प्रचलति गेहे क्लेशः वर्तते कुटुम्बानां परिपालनं न भवति अन्नस्य अभावः जायते तर्हि किं कर्तव्यम् आपद्धर्म विषये। तथा च याज्ञवल्क्यः क्षात्रेण कर्मणा जीवेत् विषां वाप्यापदे द्विजः निस्तीर्यतामथात्मानं पावयित्वा न्यसेत् पथि। क्षात्रेण कर्मणा यदि ब्रह्मकर्मणा ब्राह्मणस्य नियतेन कर्मणा तस्य आजीविकायां भवति क्लेशः कुटुंब परिपालने भवति दुःखं तर्हि क्षात्रेण कर्मणा जीवेत्। तो छात्रेण कर्मणा इत्युक्ते
क्षत्रियस्य कृते यत् कर्म नियतं शास्त्रादौ विहितं तेन कर्मणा असो विप्रः जीवेत् तां वृत्तिम आश्रयेत्। अथवा यदि चेत् क्षात्र कर्मणा अपि तस्य जीवन यापनं न भवति, तथापि क्लेशः कुटुंबस्य परिपालने भवति दुःखं, तर्हि विषां वा आप्यति आपदि द्विजः। विषाम इत्युक्ते वैश्यानां कृषि गौरक्ष वाणिज्यम वैश्यकर्म स्वभावजम तो कृषि गौरक्ष वाणिज्यम यद वर्तते तेन कर्मणा असो विप्रः जीवेत वृत्तिम आशयेत। आपदि सामान्य नहीं, आपदि। तथा च न शूद्रवृत्त्या कदापि, शूद्रवृत्त्या कदापि न जीवेत, शूद्रस्य वृत्तिं न आश्रयेत। यथा चाह मनः उभाभ्याम अप्याजीवंस्तु कथं स्यादिति चेत् भवेत् कृषि गोरक्षमास्थाय जीवेद् वैश्यस्य जीविकाम्। आपद्यपि नहीं तो तर्हि किम, तो यदि चेत् उभाभ्याम ब्राह्मण क्षत्रियाभ्याम कर्मभ्याम ब्राह्मणस्य जीवने भवति क्लेशः, तस्यां परिस्थितो वैश्यस्य वृत्तिम आश्रयेत्। तस्मात् कृषि गोरक्षमास्थाय जीवेद् वैश्यस्य जीविकाम्। वैश्यस्य जीविकां धारयेत्। आपद्धर्मः वर्तते, तो आपद्धर्मे जो ही ब्राह्मणः स क्षत्रियस्य वैश्यस्य वा वृत्तिम् आश्रयेत्। तर्हि यः क्षत्रियः वर्तते, यः वैश्यः वर्तते, यः शूद्रः वर्तते, तस्य जीवने अपि आपत् आगच्छति। तस्य आपद्धर्मः किं वर्तते? किं वैश्यः ब्राह्मणस्य वृत्तिम् आश्रयेन्न वा? यतो हि आपद्धर्म वर्तते। प्रतिग्रह यदि वैश्यस्य कृषि गौरक्ष वाणिज्यादिभिः व्यवहारे भवति क्लेशः, कुटुंब भरणे भवति दुःखं, तर्हि असौ वैश्यः ब्राह्मणस्य क्षत्रियस्य वा वृत्तिम् आश्रयेन्न वा आश्रयेत्। धर्मशास्त्रकारस्य मते नैव। यतो हि हीनस्य वृत्तिम् आश्रयेत्, परं हीनः उत्तमस्य श्रेष्ठस्य वृत्तिं न आश्रयेत्। न कथं तावत्? आपद्यपि न हीनवर्णेन ब्राह्मीं वृत्तिम् आश्रयणीया। वृत्ति आश्रय न ब्राह्मी वृत्ति, किंतु ब्राह्मणेन क्षात्री, क्षत्रियेण वैश्य संबंधिनी, वैश्येन च शूद्री इत्येवं स्वानन्तरहीन वर्ण वृत्तिरेव। अतः अजीवन्तः स्वधर्मेणानन्तरां पापीयसीं वृत्तिम् आतिष्ठेन्न तो कदाचित् ज्यायसीम् इति वसिष्ठस्य वचनम्। किमुक्तम् अस्य वचनस्य? अजीवन्तः स्वधर्मेण, स्वधर्मेण न यदि जीवने भवति क्लेशः दुःखं, व्यवहारे सौकर्यं न विद्यते, तर्हि अजीवन्तः स्वधर्मेण अनन्तरां द्वितीयां पापीयसीं वृत्तिम् आतिष्ठेः न तो कदाचित् ज्यायसीं वृत्तिं। ज्यायसीं नहीं, श्रेष्ठस्य ज्यायसीं वृत्तिं नहीं।
ज्यायसी च ब्राह्मे वृत्ति कदाचिदपि शूद्रो वा क्षत्रियो वा वैश्यो वा ब्राह्मीं वृत्तिं न आश्रयेत न च पौरोहित्यं कुर्यात्। जब पौरोहित वृत्त्या एव अस्माकं जीवनं चलेत तथा न तथा च स्मृत्यन्तरेऽपि वर्तते। उत्कृष्टं वापकृष्टं वा तयोः कर्म न विद्यते मध्यमे कर्मणि हित्वा साधारणे हिते शुद्धस्य उत्कृष्टं ब्राह्मं कर्म न विद्यते यथा ब्राह्मणस्यापकृष्टं शौद्रं कर्म। ब्राह्मणस्य कृते शौद्रं कर्म न मध्यमे क्षत्रिय वैश्य कर्मणि पुनः आपदगत सर्ववर्ण साधारणे इति शुद्धश्च आपदगतो वैश्यवृत्त्या शिल्पैर्वा जीवेत्। परंतु शुद्धस्य कृतेपि तो क्षत्रियस्य वैश्यस्य या वृत्ति वर्तते तो वैश्यवृत्त्या शूद्रोपि जीवेत् शिल्प का कर्मणा। शिल्पैर्वा शुद्धस्य द्विज शुश्रूषा तया जीवन वणिक भवेत् शिल्पैर्वा विविधैर्जीवेत् द्विजाति हितमाचरन्। जैः कर्म अनेन प्रकारेण तो आपद धर्मस्य विवेचनं प्रामुख्येन अत्र वर्तते। यत् वैश्यवृत्त्यापि जीवतः ब्राह्मणस्य दत्तपनीयं तदाह तब वैश्यवृत्त्या जीवनं भवेन्न वा फलो वैश्यवृत्त्या यदि ब्राह्मणः आपत्काले जीवनं यापयति तब वैश्यस्य कार्यं किन्तु वणिक् कृषि गौरक्ष वाणिज्यं वैश्यकर्म स्वभावजं। तब वैश्यस्य कृते व्यापार कर्म वणिक् कर्म प्रामुख्येन भवति। वणिक् शब्दस्य निर्वचनं निरुक्ते किं कृतं वणिक् पण्यं नेनेक्ति। तो तत्र काचित् सीमा वर्तते। सीमा किमस्ति यत् कस्य व्यापारं ब्राह्मणः कुर्यात् कस्य वा न कुर्यात् कस्य द्रव्यस्य व्यापारेपि सीमा तत्र कृता। ब्राह्मणः यदि वैश्यवृत्त्या जीवनं धारयति तर्हि तत्र किं कुर्यान् न वा कुर्यात् फलोपलक्षौम सोममनुख्यापोपविरुधः तिलौदनरसक्षारां दधि क्षीरं घृतं जलं शस्त्रासवमधुच्छिष्टं मधुलाक्षा च बर्हिषः मृच्छर्म पुष्प कुतपके शतक्राविषक्षितिः कौशेय नीललवण मांसैक सफशीसकान् शाकार्द्रौषधिपीन्याक पशुगन्धांस्तथैव च वैश्यवृत्त्यापि जीवन्नो विक्रीणीत कदाचन। वैश्यवृत्त्यापि यदि वणिक् कर्मणि रतः विप्रः तथापि तस्य कृते काचित् मर्यादा स्थापिता ग्रन्थकारेण। यत् किं कुर्यात् जो एतानि यानि वस्तूनि फलानि कदलीफलादीन् बद्रीफलम् इति नारदः स्वयं शीर्णानि पर्णानि फलानां बदरेङ्गुदे रज्जुः कार्पासिकं सूत्रं तच्चेत् अव्यकं भवेत् उपलं मणिमाणिक्याद्यस्ममात्रम्। अतः फलम् उपलम् इत्युक्ते मणिमाणिक्यादिकम् अतसि सूत्रे निर्मितम्। एतेषां वस्तूनां विक्रयणे भवति दोषः। धर्मार्थं विक्रियं नेयास्तिलाधान्येन तत्समाः। परंतु धर्मार्थं धर्मकर्मार्थं यदि चेत तिलानां विक्रयणे व्यापारे ब्राह्मणः नियतः वर्तते तर्हि
तद्धान्य समम तिल समम धान्यम नेयात् इति विनिमयः भवति वस्तुना क्रयणं क्रियते। ग्रामस्य काचित् भारतस्य प्राचीना व्यवस्था आसीत् यत् वस्तूनां विनिमयः भवति स्म द्रव्यं विनैव। तो द्रव्यं तो साक्षात् रौप्यकादिकं न दीयते स्म, अपि तु एकस्य अन्नस्य अथवा फलस्य कृते एतत् अन्नं मया स्वीकर्तव्यम् अस्ति इति आह। लाक्षालवन मांसानि पत्नीयानि विक्रये पयोदधि च मध्यम च हीनवर्णकराणि च लाक्षालवन मांसानि तेषां विक्रयणेपि दोषः वर्तते। अतः आपत्काले कुत्र भोजनं कर्तव्यं न वा कर्तव्यम् इत्यपि भवति चिन्तायाः विषयः। आपद्गतः संप्रगृह्णन् भुञ्जानो वा यतस्ततः न लिप्यते येन सा विप्रः ज्वलनार्कसमोहि सः। आपत् सामान्येन अयं धर्मः न विहितः। आपद्गतः संप्रगृह्णन् भुञ्जानो वा यतस्ततः, स्वेच्छया यदि अन्नं न लभ्यते बहुप्रयासे कृते सत्यपि ब्रह्मवृत्त्या यदि जीवनं न प्रचलति तर्हि यतस्ततः यत्र क्वापि धनं प्राप्यते भोजनं प्राप्यते ततः गृह्णीयात्, तस्य पापं न युज्यते। ज्वलनार्कसमोहिसः ज्वल असौ विप्रः असौ ब्राह्मणः जतः जथा भगवान् भास्करः दोषेण न लिप्यते तद्वदेव अयमपि ब्राह्मणः आपद्गतः संप्रगृह्णन् भुञ्जानो वा यतस्ततः न लिप्यते न सा विप्रो ज्वलनार्कसमोहिसः। अतः कृषिः शिल्पं भृतिर्विद्या कुशीदं शकटं गिरिः सेवानूपं नृपो भैक्षम आपत्तौ जीवनानि तु। कृषि इति तु आपत्काले एभिः कर्मभिः जीवनं यापयेत्। तानि च कर्माणि कृषिः शिल्पं भृतिः दासत्वस्वीकरणं विद्या कुशीदम् इत्युक्ते किं तो यथा कुशीदं विद्या ब्याजेन धनस्य संकलनं, शकटं शकटचालनेन, गिरिः गैरिकमृत्तिकायाः व्यापारेण, सेवानूपं नृपः भैक्षम आपत्तौ जीवनानि तु आपत्काले जीवनयापनस्य एतानि साधनानि ग्रंथकारेण प्रदर्शितानि। अतः एभिः कर्मभिः जीवनं यापयेत्। बुभुक्षितस्त्रिहं स्थित्वा तत्रापि भवति क्लेशः। किं क्लेशः? यदि चेत् अन्नं क्वापि न लभ्यते, नियमेन जीवति विप्रः, गायत्री संध्यापूतः ब्राह्मणः, परंतु आपद्गतः गृहे भोजनं न लभ्यते, तत्र किं कर्तव्यं? तब बुभुक्षितस्त्रिहं स्थित्वा दिनत्रयं स्थित्वा बुभुक्षितः यत् स्वः भगवान् दास्यति, ईश्वरः परमेश्वरः दाता वर्तते, स एव धाता वर्तते, स एव जगतरक्षकः अस्ति। तस्मात् भगवतः विष्णुः एकं नाम विश्वम्भरः। कश्चित् भक्तो ब्रूते विश्वम्भरः भरस्माकं विश्वस्माद् वा बहिष्कुरु। हे विश्वम्भर ईश्वर विष्णु, तव नाम विश्वम्भरः वर्तते, विश्वम्भरतीति विश्वम्भरः। अतः अहमपि जनः अस्मिन्नेव विश्वे वसामि, तव विश्वे अहमपि भवामि। भर अस्माकं जे पौराः अस्माकं जे कुटुम्बिनः तानपि भर।
अथवा विश्वस्माद् वा बहिष्कुरु एष विश्वासः वर्तते। तत्रापि धर्मशास्त्रकारस्य आग्रहः यद् दिनत्रयं यावत् गृहे बुभुक्षितः स्थित्वा धैर्येण भावयेत् असौ ईश्वरः किमपि करिष्यति। धान्यम अब्राह्मणात् धरेत् परन्तु तत्रापि यदि न लभ्यते तर्हि अग्रिमे दिने किं कर्तव्यं अब्राह्मणस्य ब्राह्मणात् रिक्तस्य धनं चौरवृत्त्या हरेत् इत्यर्थः। प्रतिगृह्य तदाख्येयम् अभियुक्तेन धर्मतः यदि चेत् तस्य स्वामी अधिपति वा पश्यति ताडयति तत्र सामान्येन निर्ब्रूयात् यत् मया एतत् अन्नम् एतत् द्विदलं वा यत् किमपि वा मया सङ्कलितं गृहीतं तव गृहात् तव क्षेत्रात् इति स्पष्टेन तप्त भाव्यम्। तस्य वृत्तं कुलं शीलं श्रुतम् अध्ययनं तपः श्रुत्वा राजा कुटुम्बं च धर्म्यां वृत्तिं प्रकल्पयेत्। अत्र राज्ञः अपि कर्तव्यं भवति। यदि तादृशः ब्राह्मणः कश्चित् तस्य राज्ये दुःखं प्राप्नोति आपद्गतः वर्तते विपत्तौ संकलितः विपत्तौ जीवनं यापयति तर्हि तस्य राज्ञः दायित्वं भवति यत् तस्य ब्राह्मणस्य कुलं शीलं विद्यां योग्यतां च ज्ञात्वा तादृशीं वृत्तिं तस्मै तेभ्यः दापयेत् दद्यात्। तेन प्रकारेण अस्य समग्रस्य धर्मस्य संरक्षणं भवति इति आपद्धर्मः सामान्येन साधारणेन भगवता याज्ञवल्क्येन निरूपितः। अयं धर्मः सर्वेषां कृते ज्ञातव्यः भवति। ओम विष्णवे नमः। ओम विष्णवे नमः। ओम विष्णवे नमः।